सुदेवाय कंसोधनारदगिराव्रजवासिनं त्वाम् आगमन्यदीर्नहृदय स तुगादिनेयम् आहूय कार्मुकमखच्चलतो भवन्तम् आनेतु मे न महिनो दहिनाथशायि अक्रूर भवदं कृपरश्चिराय त्वद्दर्शनाक्षमनाक्षितिपालभीत्या तस्याज्ञयैव पुनरीक्षितुमुद्यतस्त्वाम् आनन्दभारमतिभूरितरम्बभार सोऽयं रथेन सुकृति भवतो निवासं गच्छन् मनोरथगणां स्वयि धार्यमाणान् प्रार्थयन् पथि न किञ्चिदपि व्यजानात् द्रक्ष्यामि वेदशतगीतगतिं पुमांसं स्पृक्ष्यामि किं स्विदपि नाम परिष्वजेय किं वक्ष्यते स खलु मां स्यात् इत्थं निनायस भवन्मयमेव मार्गम् भूयक्रमादभिविशन् भवदङ्घ्रिपूतं वृन्दावनं हरविरिञ्जसुराभिवन्द्यम् आनन्दमग्नैव लग्नैव प्रमोहे किं किं दशाधरमवापनपङ्गजाक्षर पश्यन्न वन्धद भवद्विहृतिस्थलानि पां सुवेष्ठद भवच्चरणाङ्गितेषु किं ब्रूमहे बहुजना हि एवं तु विरला परात्मन् सायं सगोपभवनानि भवच्चरित्रगीतामृतप्रसृतकन्नरसायनानि पश्यन् प्रमोदसरिदेव विवकिलोह्यमानो गच्छन् भवद्भवनसन्निधिमन्वयासीत् तावद् ददर्श विलोकलोनं भक्तोत्तमागतिमिव प्रतिपालयन्दं भूमन् भवन्दमयमग्रजवन्दमन्दर् ब्रह्मानुभूतिरससिन्धुमिवोद्वमन्दम् सायन्दनाप्लवविशेषविविक्तगात्रौ द्वौ पीदनीलरुचिराम्बरलोभनीयो नादिप्रबञ्जधृतभूषणचारुर्वेशो मन्दस्मिदार्द्रवदनौ स युवाब्ददर्श दूरादृथा समवरुह्य न मन्थमेनम् उद्धाप्य भक्तकुलमौलिमधो बगूहन् हर्षान् कुशलानुयोगी पाणिं प्रगृह्य सबलोधगृहान्निमेध नन्देन सागममिदादरमर्चयित्वा तं यादवं तदुदितां निशमय्य वार्ता गोपीशु भूपदिनिदेशकथां निवेद्य नानाकथाभिरिहतेन निशामनशी चन्द्रागृहे किमुद चन्द्रभगा गृहेऽनु राधागृहेऽनुभवने किमु मैत्रविन्दे धूर्तो विलम्ब आशङ्गितो निशिमरुत्पुरनाथपाय ॐ नमो भगवते वासुदेवाय